अस्मिन् चराचर जगति विद्यमानानां प्रत्येकं रचनानां सृजनकर्त्रे परमपित्रे ब्रह्मणे नमः। ब्रह्मकुलगुरो ब्रह्महंसावतारस्य भगवतः श्रीकेतेश्वरस्य श्रीचरणेषु मे प्रणामः। प्रातस्मरण्यानां ब्रह्मश्री ब्रह्मचार्याणां श्रीविभूषितानां सद्गुरूणां श्री तुलसीरामजी महाराजानां कोटिशः श्रीचरणेषु मे प्रणामः। एतादृशानां परमपूज्य डॉक्टर श्री ज्ञानारामजी महाराजानां कोटिशः श्रीचरणेषु मे प्रणामः। अत्र उपस्थितान् मातृपितृशक्तियुतान् समाजस्य प्रत्येकम् आदरणीयान् सभ्यान् कोविदान् प्रणमामि। अस्माकं भारतदेशः अतिबृहत्तर भव्यं विशालं च अस्ति। अयं देशः दीर्घकालान्तरपर्यन्तं परतन्त्रः आसीत्। देशस्य प्रमुखजनाः मिलित्वा अस्मिन् देशाय संविधानस्य निर्माणम् अकरोत्। संविधानस्य निर्माणे 18 दिनानि 11 मासे 2 वर्षे समयः लगत्। ख्रीष्टाब्दे 1950 इयं संविधान अस्मिन् देशे आरम्भः अभवत्। 2016 ख्रीष्टाब्दे राजस्थान प्रान्ते बाड़मेर बालोतरा जनपदे अस्मिन् गुरुकुले ब्रह्मश्री केतेश्वर वेद विज्ञान महिलावासे प्रारम्भः अभवत्। तस्मिन् काले अस्मिन् गुरुकुले 18 ऋषिकुमाराः शिक्षाम् अलभत्। गुरुकृपाः गुरुवरः सावित्री पीठाधीश्वरः बालब्रह्मचारी तपोनिष्ठः एक हजार श्री तुलसीरामजी महाराजे एवं स्वशिष्य डॉक्टर श्री ज्ञानारामजी महाराजे महती कृपा प्रसादे अद्य सप्तशती 30 ऋषिकुमाराः शिक्षां प्राप्तवती। गुरुकुल परिसरः अतिबृहत्तर भव्यं विशालं च अस्ति। गुरुकुले उद्यानं क्रीडाक्षेत्रं कृषिक्षेत्रं धेनूनां परिसरः कक्षाकक्षे मन्दिरं च सन्ति। गुरुकुलस्य वातावरणं मधुरं भवति। सर्वे ऋषिकुमाराः मिलित्वा अस्य गुरुकुलस्य नामाक्षराणि विश्वपटले क्रीडाक्षेत्रे योगाभ्यासे वेदमन्त्रोच्चारणे प्रसिद्धम् अकरोत्। अस्य गुरुकुले 28 आचार्याः नानाविषये पारङ्गताः उच्चशिक्षायां प्राप्तवन्ति। ते मनोयोग पूर्णस्नेहः ऋषिकुमाराणां पाल्यते। दिनं दिनं च अयं गुरुकुले उन्नतिं प्रति अग्रसरः भवति इति अस्माकं कामना अस्ति। अस्मिन् गुरुकुले ऋषिकुमाराणां चहुमुखी विकासाय अनेके कार्यक्रमाः प्रयोजिताः सन्ति। यथा ज्ञानस्य वर्धनाय वाचनालय पुस्तकालये बहवः धार्मिकपुस्तकानि वेदाः उपनिषदाः गीताः रामायणाः च सन्ति। तेषु पठनेषु चारित्रिक सांस्कृतिकगुणाः उद्भवन्ति। सूचना तकनीकी ज्ञानाय 11 संगणकाः च आचार्यः अस्ति। बौद्धिक विकासाय अन्तर्सदनं प्रतियोगिताः नानाविषयाणां प्रति शनिवासरे भवति। शरीरं माध्यं खलु धर्मसाधनाय गौघृतं दुग्धं च अस्ति। योगाभ्यासेन शरीरं पुष्टं भवति। अस्मिन् गुरुकुले जीवदयानां कार्यक्रमः भवति। तेषु विभिन्नक्षेत्रेषु ज्ञानं प्राप्तवन्ति। सङ्गीतशिक्षा रसायनफलाहारे सर्वे बालकाः स्वस्थाः सन्ति। ख्रीष्टाब्दे 2023-24 अन्तर्गते अस्मिन् गुरुकुले 4 बालकाः स्केटिङ्ग् हस्तकन्दुकेन खो-खो आदि क्रीडाक्षेत्रेषु राज्यस्तरे चयनम् अभवत्। अस्य गुरुकुलस्य प्रचमं प्रसारयति। गुरुकुलस्य अवलोकनाय देशविदेशेषु अनेकाः जनाः आगच्छन्ति। अस्य गुरुकुले अस्मिन् वर्षे माध्यमिकस्तरः भविष्यति। अहं सर्वे जनानां निवेदनं कुर्याम् ते स्व ऋषिकुमाराणाम् अस्मिन् गुरुकुले प्रवेशां कृत्वा तस्य उद्धारं करिष्यन्ति। एतत् मम मङ्गलकामना अस्ति। जयतु गुरुवरः, जयतु भारत मातरं, जयतु